तत्त्ववित्तु महाबाहो तत्त्ववित्तु महाबाहो तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः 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 गुणागुणेषु वर्तन्ते गुणागुणेषु वर्तन्ते गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते इति मत्वा न सज्जते इति मत्वा न सज्जते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते।